प्रियाः श्रोतारः, आकाशवाण्याः संस्कृत साप्ताहिकी इति श्रव्य संस्कृत पत्रिकायाः अस्मिन् नूतने अंके भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनमङ्कम् आदाय पुनरेकदा उपस्थितः अस्मि अहं पुनीत त्रिपाठी। अयि सुधी श्रोतारः, अस्मत् संस्कृत भाषायां नीतिपरकाणां ये सूक्तयः ये च श्लोकाः सन्ति उपदेशानां च तानि सुभाषितानि एव। तेषु सुभाषितमेकं सुमधुरस्वरेण प्रस्तौति मम सहयोगिनी निधि झा। रे रे चातक सावधान मनसा मित्रक्षणं श्रूयताम् अम्बोदा बहवो हि सन्ति गगने सर्वेऽपि नैतादृशा केचिद्वृष्टिभिराद्रयन्ति वसुधाम् गर्जन्ति केचिद्वृथा यं यं पश्यसि तस्य पुरतो मा ब्रूहि दीनं वचः। अर्थात, ओ चातक मित्र सुनो, आकाश में हर तरह के बादल हैं, लेकिन सभी बादल एक समान नहीं होते हैं। कुछ पानी वाले बादल हैं और वह पूरे पृथ्वी को अपने बौछारों से गीला कर देते हैं, जबकि बाकी गरजने वाले बादल जो गरजते हैं और चले जाते हैं। इसलिए आप हर बादल से बारिश की भीख न मांगो। अहो सुमधुरं श्रावितम्। मित्राणि, अग्रे सरामः सम्प्रति प्रसङ्गप्रभागं प्रति, यत्र सुमधुरस्वरेण लयतालपूर्वकं श्रावयति अस्माकं सहयोगी नरेन्द्रदत्त सेमवालः। भगवती तव तीरे निर्मात्राशनोऽहम् विगत विषय तृष्णः कृष्णमाराधयामि सकल कलुष भंगे स्वर्ग सोपान संगे तरल तर तरंगे देवी गंगे प्रसीद भगवती भवलीला मौली माले तवाम्भः कणमणु परिमाणं प्राणिनो ये स्पृशन्ति अमर नगर नारी चामर ग्राहिणीनां विगत कलिकलंका टंकमंके लुठन्ति विगत कलिकलंका टंकमंके लुठन्ति। अयि श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अशेष जगतः साप्ताहिकी वार्ता आदाय उपस्थितास्ति अस्मदीय सहयोगिनी सुषमा शर्मा। गृहमन्त्रिणा अमितशाहेन केन्द्रीय राज्याभिकरणानां मध्ये भद्रतम समन्वयाय NIA इत्यन्तर्गतम् आतङ्कवादरोधि संरचनायाः स्थापनायै समाह्वानं कृतम्। प्रशासनेन जम्मू कश्मीर डेमोक्रेटिक फ्रीडम पार्टी इति दलं राष्ट्ररोधि आतङ्कवाद गतिविधीनां कृते विद्धेतर संघटनं घोषितम्। सिक्किम राज्ये सद्यः दुरापादित जलपूरकारणात् मृतकानां संख्या विवर्ध्य 29 सञ्जातास्ति। शताधिकाः जनाः साम्प्रतमपि विलुप्ताः सूच्यन्ते। एशियाई क्रीडासु पुरुष क्रिकेट लक्ष्य साधक बैडमिंटन मल्लयुद्ध प्रतियोगितासु भारतीय दलं हंगचौ नगरे प्रचल्यमाणासु क्रीडासु 13तमे दिवसेऽपि पदक विजितुं प्राङ्गणे अवतरिष्यति। केन्द्रीय मन्त्रिणा हरदीप सिंह पुरिणा नवदिल्ल्यां नागर स्थानीय निकायानां क्षमता निर्माणे राष्ट्रिय कार्यशालैका संबोधिता। मान्याः श्रोतारः,
अद्य ज्ञानविज्ञानसाक्षात्कारप्रभागे अस्माभिः साकं विद्यन्ते राजस्थानराज्ये संस्कृतशिक्षणनिरतः डॉक्टर कौशल तिवारीवर्यः। तेषां साक्षात्कारं विधास्यति साहित्याकादमी पुरस्कारप्राप्तः मम सहयोगी युवराज भट्टराय। अद्य अस्माभिः साकं विशिष्ट संवादाय उपस्थितः अस्ति प्रसिद्धः संस्कृतस्य आधुनिकः युवकविः साहित्य सौहित्य समूर्जित मेधा मण्डितः राजस्थान राज्ये संस्कृत शिक्षण निरतः डॉक्टर कौशल तिवारीवर्यः। असौ संस्कृत जगति निज आधुनिक विधासु काव्य कवने सविशेषं प्रसिद्ध्यति। तिवारीवर्य नमस्कारः। संस्कृत साप्ताहिकी कार्यक्रमे भवतां हार्दं स्वागतं व्याहरामि। प्रसन्नो अस्मि भवतः सत्कारेण भवते युवकवये धन्यवादः। मान्य महोदय, भवान् खलु संस्कृत कविः। भवता निज लेखने आधुनिक साहित्यिक विधाः सन्ति बहुशः अंगीकृताः। अहं ज्ञातुमिच्छामि यत् संस्कृते नूतन विधानां स्वीकरणस्य सामर्थ्यं कथमस्ति, कृपया प्रोच्यताम्। सुष्ठुः प्रश्नः उत्थापितः भवता। आधुनिक संस्कृत साहित्यस्य आकाशः अतीव विशालः अस्ति। संस्कृतेतर विविध भारतीय भाषाणां सम्पर्केण आधुनिक संस्कृत साहित्यस्य क्षेत्रे महत् परिवर्तनं जातम्। तत्र ताः नानाविधाः प्रविष्टाः या विविध भाषासु पूर्वमेव प्रसिद्धाः आसन्। इत्थमेव स्वतन्त्रता प्राप्त्यनन्तरं भारतीयेतर विदेशी भाषाभिः सह अपि संस्कृत साहित्यकारस्य परिचयः जातः। ग्लोबलाइजेशन इति यत् वैश्वीकरणम् अपि कथ्यते, तत् कारणात् अपि संस्कृत साहित्येः बहुविधाः आगताः। संस्कृत भाषा ईदृशी भाषा वर्तते यत् सर्वसाहित्ये विधानां स्वीकरणं तत्र जातम्। यदा पारसी शैली परक नाटकानाम् अभिनय भारते प्रारब्धः, तेषां नाटकानाम् अपि प्रभावः संस्कृत साहित्ये जातः। आधुनिक समये पद्य काव्य क्षेत्रे लोरी, कव्वाली, सोहर इत्यादयः या विधाः भारतीय भाषासु प्रसिद्धा, तासु विधासु संस्कृते अपि लेखनं सततं भवति। विदेशी काव्यानां प्रभावेण हाइकु काव्यानि, तांका काव्यानि, शिजो काव्यानि, सोनेट काव्यानि लिखितानि काव्यकारैः। तत्र प्रसिद्धः रचनाकारः वर्तते अभिराज राजेन्द्र मिश्र वर्यः। उर्दू पारसी भाषायां गजल इति यत् काव्य प्रकारं प्राप्यते, तदपि संस्कृत साहित्ये वर्तमान काले प्रसिद्धं वर्तते। प्रसिद्धाः गजलकाराः सन्ति जगन्नाथ पाठकः, भट्ट मथुरानाथ शास्त्री, मंजूनाथः, अभिराज राजेन्द्र मिश्रः, आचार्य राधावल्लभ त्रिपाठी इत्यादयः। इत्थमेव गद्य साहित्ये जासूसी कथा अपि प्राप्यते। स्पष्टकथा इति संस्कृत भाषायां। यथा नारायणदासस्य हत्याकारी कः ग्रन्थः। नेकाः उपन्यासाः अपि संस्कृते प्राप्यन्ते। नाट्यसाहित्ये अपि ओपेरा शैली प्रभावः दृश्यते। संस्कृत भाषा नमनशीला भाषा, तत्र आदान प्रदान प्रक्रिया सततं प्रचलति। अस्मात् कारणात् एव संस्कृत भाषा जीविता भाषा। कविवर्य, प्रोच्यते यत् साहित्यं समाजस्य दर्पणः भवति, किन्तु किमेतद् उचितमस्ति यत् संस्कृत साहित्यमपि केवलं समाजस्य दर्पणत्वेन एव वर्तेत? समालोचना क्षेत्रे प्रसिद्धं कथनं वर्तते यत् साहित्यं समाजस्य दर्पणः भवति। समाज संपर्केण एव कोऽपि कविः स्वकीय काव्ये यथार्थं लिखति। केवलम् आदर्शानाम् उल्लेखः एव न पर्याप्तः। काव्ये वर्तमान समयस्य आवश्यकता वर्तते यत् समाजस्य यथार्थ वर्णनम् अपि तत्र भवेत्। तदेव समाजे परिवर्तनं भविष्यति। प्राचीन कविः शूद्रकः अपि मृच्छकटिक नाटके समाजस्य यथार्थ चित्रणं करोति। इत्थमेव कुट्टनीमत्त काव्ये अपि समाजस्य यथार्थ वर्णनं प्राप्यते। समयः साक्षी अस्ति यत् काव्य प्रभावेण समाजे क्रांतिपरक घटनाः जाताः वा तासु घटनासु साहित्यस्य महनीयं योगदानं प्राप्यते। भारतीय स्वतन्त्रता आन्दोलने अपि संस्कृत साहित्यस्य योगदानम् उल्लेखनीयम् अस्ति। आचार्य राधावल्लभ त्रिपाठी महोदयेन स्वकीय ग्रन्थे अस्य विशदं वर्णनं कृतम्।
समसामयिक विषयेषु संस्कृत रचनाकाराः प्रायेण लिखन्ति एव, यथा निठारी हत्याकांड, निर्भया हत्याकांड, खाड़ी युद्ध, कोरोना कालः वा समाजस्य यथार्थ वर्णनं कृत्वा कविः स्वकीयम् उत्तरदायित्वं निर्वहति। मान्य महोदय, भवान् छन्दोमुक्त रचनार्थं सुख्यातः अस्ति। वयं पश्यामो यत् संस्कृतस्य रचनाकाराणां पुरतः एकं कठिनं समाह्वानं वर्तते यत् ते छन्दोबद्धरचनायै बाध्याः विधीयन्ते। किमस्ति अस्मिन् विषये भवताम् अभिमतम्? कृतसाहित्ये मुक्तछन्दोबद्धरचनाः दृश्यन्ते। छन्दोमुक्तरचनाः इति कथनं समीचीनं न प्रतीयते, यतोहि उक्तं भरतमुनिना छन्दोहीनो न शब्दो अस्ति, न च छन्दः शब्दवर्जितम् इति। इत्थमेव आधुनिकः आचार्यः राधावल्लभ त्रिपाठी महोदय अपि स्वकीये अभिनवकाव्यशास्त्रग्रन्थे कथयति यत् नास्ति छन्दोहीनं काव्यम्। वस्तुतः मुक्तछन्दकाव्यं कथनं समीचीनं भाति, यतोहि तत्र किमपि पूर्वनिर्धारितं छन्दं न भवति, तत्र एकः आन्तरिकलयः भवति। यथा आचार्य राधावल्लभः कथयति, छन्दोऽपि द्विविधम्, पिङ्गल शास्त्र प्रतिपादित नियमानुबद्धं काव्ये अन्तर्निहितं च। मुक्तछन्द काव्ये तावद् अन्तर्निहितं छन्दो भवति। यत् कथ्यते संस्कृत रचनाकाराः छन्दोबद्ध रचनायै पारंपरिक छन्दोबद्ध रचनायै इति बाध्या, तत्र न समीचीनम्। आधुनिक संस्कृत साहित्ये पारंपरिक छन्दोबद्ध काव्यानि अपि प्राप्यन्ते, मुक्त छन्दोबद्ध काव्यानि च अपि। मुक्त छन्दसि समसामयिक रचनानां चित्रणं सहजेन भवति। मुक्त छन्दोबद्ध काव्यानि तु प्रत्येकम् आधुनिक भारतीय भाषायां प्रसिद्धानि सन्ति। तिवारीवर्य, जनानाम् आक्षेपो वर्तते यत् संस्कृतसाहित्येषु केवलं धार्मिक्योः भावनाः आधिक्येन भवन्ति। एतद्विषये साहित्यकारत्वेन किमस्ति भवतः अभिमतम्? प्रायः जनाः चिन्तयन्ति यत् संस्कृते तु केवलं धार्मिक भावनानाम् एव चित्रणम् आधिक्येन भवन्ति। तत्र स्तुतिपरकरचनाः, प्रशस्तिपरकरचनाः वा सहजेन दृश्यन्ते। वस्तुतः अस्मिन् आक्षेपे सत्यता अपि विद्यते एव, यतोहि सुगमतया संस्कृतरचनाकारः धार्मिक भावनायुक्तानि काव्यानि रचयितुं समर्थः, किन्तु एतम् आक्षेपम् आधुनिक काव्यक्षेत्रे कविः खण्डयति। आधुनिक काव्यक्षेत्रे नाना विषयबद्धाः रचना लभ्यन्ते। तत्र खाड़ी युद्धम् अधिकृत्य अपि रचनाः मिलन्ति, तु कृषक आधारित काव्यम् अपि तत्र विद्यते। इत्थमेव आधुनिक संस्कृत काव्ये श्रमिकस्य अपि चित्रणं भवति। इदानीं तु संस्कृत महाकाव्येषु स्त्रीः अपि नायकत्वेन तिष्ठति। दलित विमर्शः, स्त्री विमर्शः, आदिवासी विमर्शः अपि संस्कृत काव्ये अधुना प्रचलति। तिवारीवर्य, किमपि सारस्वत साधना विषयकं वैयक्तिकं प्रश्नं पृच्छामि तावत्। निज सारस्वत जीवने सर्वाधिकं महत्वपूर्णं साहित्यिकम् अनुष्ठानं किम् अनुष्ठितं भवता? कृपया श्रोतृजनेभ्यः प्रतिपाद्यताम्। स्वत जीवनं दीर्घं तु न, तदापि मया आधुनिक विधासु कार्यं कृतम्। मुक्तछन्दसि मया अनेकाः कविता लिखिताः, हाइकु काव्यानि, टाङ्क्या काव्यानि अपि लिखितानि। इत्थमेव गजल गीतिषु अपि मम रचनाः। मया अनुवादः अपि कृतः। उर्दू, राजस्थानी, हिंदी, आंग्ल भाषा इत्यादि विविध भाषाभ्यः संस्कृत भाषायाम् अनुवादः कृतः। अधुना हाइकु काव्यानां संकलनस्य शीघ्रमेव प्रकाशनं भविष्यति। तस्य नाम अस्ति कालगलन्तिका। तत् हाइकु शतकम् अस्ति। तस्य विशेषता वर्तते यत् हिंदी, राजस्थानी, मराठी, गुजराती, बांग्ला, नेपाली भाषायां च प्रत्येकं हाइकु काव्यस्य अनुवादः सः एव वर्तते। अनुवादकर्तारः तु भिन्न भिन्नः। इत्थमेव
विविध भाषाभ्यः स्त्रीविमर्श परक काव्यानां संस्कृत अनुवाद संकलनस्य अपि प्रकाशनं भविष्यति अचिरेण अहं राष्ट्री इति नाम्ना। आधुनिक संस्कृत काव्य शास्त्रस्य समीक्षा इत्युपरि एकस्य ग्रन्थस्य अपि लेखनं प्रचलति। अथ काश्मीर भाषायां प्रसिद्धः लल्यध्यद् लल् इति तस्याः काव्यानां संस्कृत अनुवादः हिन्दी अनुवादः च अपि चलति। आचार्यवर्य, भवता संस्कृत साहित्यस्य अनुद्घाटिताः पक्षाः प्रदर्शिताः, संस्कृत प्रेमिणाम् उत्साहः च वर्धितः। एतदर्थं वयं सर्वे भवते हार्दभावेन धन्यता वचांसि निवेदयामः। नमो नमः। भवन्तं समेत्य समस्त आकाशवाणी दलाय मम धन्यवादः। अयि श्रोतारः, आगच्छन्तु संस्कृत दिग्दर्शने प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति मम सहयोगी पुरुषोत्तम शर्मा। श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य भारतीय दार्शनिकानुसन्धान परिषदश्च संयुक्त तत्त्वावधाने 10 दिवसीया राष्ट्रिया स्वाध्याय कार्यशाला सम्पन्ना। सर्वदर्शन संग्रहमाश्रित्य एषा कार्यशाला बुधवासरे पूर्णाभवत्। उत्तराखण्ड संस्कृत अकादम्या संस्कृत मास महोत्सवः समायोजितः। संस्कृत महोत्सवः श्रावण पूर्णिमातः भाद्रपद पूर्णिमा यावत् आमानितः। दिल्लीस्थेन वेद संस्थानेन वेब्स इत्यास्याः संस्थायाः तरुणतरङ्गेन च रविवासरे सितम्बर 24 एकदिवसीया राष्ट्रिया संगोष्ठी समायोजिता। अस्यां संगोष्ठ्यां देशस्य नैके विद्वांसः शोधार्थिनश्च उपस्थिताः अवर्तन्त। उत्तरप्रदेशस्य वाराणस्याः नारदघट्टस्थे दत्तात्रेय मठे 13 शास्त्रार्थसभा आयोजिता। बुधवासरे आयोजितायां सभायां विद्वद्भिः नैके विषयाः परिचर्चिताः। धन्यवादः पुरुषोत्तम शर्मणे। अयि रसिकाः श्रोतारः, अद्य बालवल्लरी प्रभागे मम सहयोगिनी निधि तिवारी प्रस्तौति रुचिकराम् एकां प्रहेलिकाम्। प्रियाः बालाः, अद्य अहम् एकां प्रहेलिकां कथयामि। शृण्वन्तु एताम्। मेघश्यामोऽस्मि नो कृष्णो, महाकायो न पर्वतः, बलिष्ठोऽस्मि न भीमोऽस्मि, को अस्मि अहम् नासिकाकरः। उत्तरमस्ति गजः। धन्यवादाः। अहो, रुचिकरा प्रहेलिका। मान्याः श्रोतारः, अग्रिमप्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं भाषा संगमम्। प्रथमं वाक्यमस्ति, उपनिषदः हिन्दूधर्मस्य महत्वपूर्णाः श्रुतिधर्मग्रन्थाः सन्ति। पहला वाक्य है, उपनिषद हिंदू धर्म के महत्वपूर्ण श्रुति ग्रंथ हैं। कुमाऊनी में उपनिषद हिंदू धर्मक बहुते महत्वपूर्ण श्रुति धर्म ग्रंथ हैं। द्वितीयं वाक्यमस्ति, उपनिषदां संख्या 800 प्राया अस्ति। दूसरा वाक्य है, उपनिषदों की संख्या लगभग 108 है। कुमाऊनी में उपनिषद लगभग 108 हैं। तृतीयं वाक्यमस्ति, मुख्याः उपनिषदः 13 सन्ति। तीसरा वाक्य है, मुख्य उपनिषद 13 हैं। कुमाऊनी में मुख्य उपनिषद 13 हैं। धन्यवादाः। प्रियाः श्रोतारः, कार्यक्रमस्य नूतनतायै भवतां प्रतिक्रियाः अस्मान् प्रेरयन्ति। एतदर्थं वयं कृतज्ञतां प्रकटयामः। भवन्तः कार्यक्रमसम्बद्धाः स्वीय प्रतिक्रियाः ईमेल माध्यमेन प्रेषयितुं च प्रार्थ्यन्ते। अस्माकं ईमेल सङ्केतो वर्तते samskritasaptahiki@gmail.com इति। साम्प्रतं तु समागतास्ति अस्य अङ्कस्य विरामवेला। प्रयाणाय च सम्प्रति अनुज्ञापयन्तु भवन्तः। आगामि सप्ताहे नवमेकं रञ्जकम् अङ्कमादाय यथासमयं पुनर्मिलामः। तावत्पर्यन्तं सर्वेभ्यः सादरम् अभिवादनं भवतु। तावत् शुभं मङ्गलं च।